प्रणतोऽस्य वेङ्कटपतेर्विष्णो परां प्रेयसी तद्वक्षस्थलनित्यवासरसिका तत्क्षान्तिसंवर्धिनी पद्मालङ्कृतपाणिपल्लवयुगां पद्मासनस्थां श्रियं वात्सल्यादिगुणोज्ज्वलां भगवती वन्दे जगन्मातरम्। पद्मावती पाहि अलमेल्मङ्गा पद्मनाभप्रिया अलमेल्मङ्गा पद्मोद्भवा पाहि अलमेल्मङ्गा पद्मालया पाहि अलमेल्मङ्गा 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 पाहि हरिप्रिये अलमेल्मङ्गा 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 पाहि मां पाहि अलमेल्मङ्गा। भुजं प्रसन्नवदनं ध्याये सर्वविघ्नोपशान्तये यशस्तिरदवक्तार्याः वारिज्याव्रजतं विघ्नं निघ्नं दयतं विश्वक्षेणं तमाश्रये। श्री गोविंद गोविंद महाविष्णुस्य प्रवर्तमानः आर्द्यब्राह्मणः सहितवरागले वैवस्वन्मन्त्रे कलिगे प्रथमपादे जुम्भोदीपे भारतवर्षे भरतखण्डे मेरोः दक्षिणदिग्भागे आग्नेयप्रदेशे कृष्णकावेर्यो मध्यदेशे समस्त देवता ब्राह्मण हरिहरजनितो अस्मिन्वर्तमान व्यवहारिक प्रभवादि षष्ठी संवत्सराणां मध्ये पराभनाम संवत्सरे दक्षिणायणे ग्रीष्मऋतौ आषाढमासे बहुलपक्षे षष्ठीम्यां रेवती नक्षत्रे युक्तायां भौम्यवासरायुक्तायां राजा राष्ट्र अभिवर्धड्डं लोकक्षेमाभिवर्धड्डं अस्य यजमानस्य మీ పేరు గోత్రం మనసులో అనుకోండి సార్. గోత్రస్య నామధేయస్య పత్ని సమేతస్య పుత్రస్య సపుత్రకస్య క్షేమ స్థైర్య ధైర్య వీర్య విజయ హభయ ఆయుః ఆరోగ్య ఐశ్వర్య అభివర్ధడ్డం సకల కార్య అనుకూల సిద్ధడ్డం శ్రీ పద్మావతి సమేత శ్రీ శ్రీనివాస స్వామినః కళ్యాణోత్సవ ఆచార్యముఖేన అద్య కరిష్యే. గోవింద లక్ష్మీ రమణ గోవింద.
पवित्रेण विचर्षणिः यः पोदा स पुनातु मा पुनन्तु मा देवजनाः पुनन्तु मनवो धिया पुनन्तु विश्व आयवः जातवेद पवित्रवद पवित्रेण पुनाहि मा शुक्रेण देवदेद्यत् अग्ने क्रत्वा क्रतु गुम्रण यत् पवित्रमर्चिषे अग्ने विततमन्तरा ब्रह्मतेन पुनेमहे उभाभ्यां देवसवितः पवित्रेण सवेन च इदं ब्रह्म पुनेमहे ऐश्वदेवे पुनते देव्यागात् यस्यै बह्वे स्तनुवा वेदपृष्ठाः तया मुदन्तसदमाद्येष वयज्ञस्यामपतयोरयेणां वैश्वानरो रश्मिभिर्मा पुनातो वादप्राणेन शिरोमयोभोः या वा पृथिवे पयसापयोभिः ऋतावरे यज्ञये मा पुनेतां बृहद्भिः सवितास्त्रभिः वर्षिष्ठैर्देवमन्मभिः अग्नेदक्षैः पुनाहि वा येन देवा अपनत येनापो दिव्यङ्गशः तेन दिव्येन ब्रह्मणा इदं ब्रह्म पुनेमहे यः पावमानेरध्येते ऋषभिः सम्भृतगुं सर्वगुं सपूतमश्नाते स्वदितं मातरिश्वना पावमानेर्यो अध्येते ऋषभिः सम्भृतगुं तस्मै सरस्वते दुहे क्षीरगुं सर्पैर्मदोदकं पावमाने स्वस्तयनेः सुदोघाहि पयस्वतेः ऋषभिः सम्भृतोरसः ब्राह्मणे स्वमृतगुम् इदं पावमानेर्दिशन्तु नः इमं लोकमथो अमुं कामान् समर्धयन्तु नः देवैर्देवै समाभृताः पावमाने स्वस्तयनेः सोदोघाहि घृतश्च्युतः ऋषिभिः सम्भृतोरसः ब्राह्मणे स्वमृतगुम् इदं येन देवा पवित्रेण आत्मानं वणुते सदा तेन सहस्रधारेण पावमान्यपुनन्तु मा प्राजापत्यं पवित्रं सतोऽद्यामगुं हिरण्मयं तेन ब्रह्मवितो वयं पोतं ब्रह्म पुनेमहे इन्द्रसुनीते सह मा पुनातो सोमस्वस्त्यावरुणः समेत्य यमो राजा प्रभृणाभिः पुनातु मा जातवेदा मोर्जयन्त्या पुनातो भूर्भुवस्वः तच्छंयोरावृणेमहे गातुं यज्ञाय गातुं यज्ञपतये देवे स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वञ्जगातु भेषजं षण्णोऽस्तु द्विपदे षञ्चतुष्पदे ॐ शान्ति शान्ति शान्तिः स्वाग्नर्तवो वर्धयन्तो संवत्सरार्षाय याने सत्या संदिव्येन देदेह रोचनेन विश्वा आभाहे प्रदेशश्च तस्रः सञ्चभ्यस्वाग्ने प्रजाबोधये नमुच्चातिष्ठ महते सौभागायः माचारिषदुपसत्ताते अग्ने ब्रह्माणस्ते यशसः सन्तो मान्ये त्वामग्ने वृणते ब्राह्मणा इमे शिवो अग्ने संवरणे भवानः सपत्नः नो अभिमातिदिच्च स्वेगये जागृह्य प्रायुज्यन् इहैवाग्ने अधिधारयारयं मात्र निक्रन्
इहैवाग्ने अधिधारया रयं मात्वा निक्रन् पूर्वचितो निकारिणाः क्षत्रमग्ने स्वयमस्तुभ्यमुपसत्ता वर्धतान्ते अनुष्ठुतः क्षत्रेणाग्ने स्वायुस्सज्ञरभस्व मित्रेणाग्नमित्रधेये यतस्व सजातानां मध्यमस्था धीराज्ञामग्न विहव्यो देदेह आदिनिहो आतिश्रद्धो त्यजत्यमत्यरादिमग्न वैश्वाह्यज्ञदुरितासहस्वाधास्मभ्यज्ञ सह वेरज्ञरयन्दः अनादृश्यो जातवेदा अनश्रुतो विरालग्न क्षत्रभृद्दे देह विश्वा आशाः प्रमुञ्चन्मानोषैर्भिः शिवाभिरद्य परे बाहिनो वृद्ध बृहस्पते सवितर्बोधयेः नज्ञसग्नशेत चित्सन्तराज्ञसग्नशेषाधे वर्धयेन महते सौभागाय विश्वाय नमनो मदन्तो देवाः अमात्र भूयादथ यद्यमस्य बृहस्पते अभिषत्तेरमुञ्जः प्रत्योहतामश्विना मृत्युमस्माद्देवानामग्ने भिषजाशचेभिः उद्भयन्तमसस्परेष्वः पश्यन्त उत्तरम् देवं देवत्रासौर्यमगन्मज्योतिरुत्तमम् ऊर्ध्वा अस्य समिधो भवन्त्योर्ध्वा शुक्रा शोचेऽग्निष्यग्नेः द्युमत्तमा सुप्रते एकस्य सूर्णोः तनो न पादसरो विश्ववेदा देवो देवेषु देवः पाध्वा अनक्त्वमध्वा घृतेन मध्वा यज्ञं नक्षसे प्रेणानो नराशज्ञ अग्ने सुकृद्देवः सविता विश्वभारः अच्छायमेते शवसा घृतेन लानो वह्निर्नमसा अग्न्यग्स्रुजो अध्वरेषु प्रयत्सु सयक्षदस्य महिमानमग्ने स ये मन्त्रासु प्रयसः वसुश्चेतिष्ठो वसुधातमश्च द्वारो देवेरन्वस्य विश्वे व्रता ददन्ते अग्नेः उरुव्यच सोधाम्नापत्यमानाः ते अस्य योषेण दिव्येन योना उषासा नक्ता इमै यज्ञमावतामध्वरन्नाः देव्या होतारा ऊर्ध्वमध्वरन्नोऽग्नेर्जिह्वामभिगृणीतम् कृणुतन्नस्वेट्यं तिस्रो देवेर्बर्हिरेदज्ञसादन्विला सरस्वते भारते महे गृह्णाना तन्नस्त्वरे पमद्भूतं वरुक्षोत्पष्टा सुवीरम् रायस्पोषं विश्यतु नाभिमस्मे वनस्पते वसृजाररानस्मना देवेषु अग्निर्हव्यज्ञशामिता सोदयाते
अग्ने स्वाहा कृणुहि जातवेद इन्द्राय हव्यम् विश्वे देवा हविर्दञ्जोषन्ताम् पिबो अन्नारय वृधस्वमेधा श्वेतस्य शक्तिनियुतामभिषेः ते वायवे समानसो वितस्थुर्विश्वे नर स्वपत्यानि चक्रुः रायेणो यज्ञतो रोदसे मे राये देवे दिशनाधाति देवम् अथ वायुर्नियुतस्ततश्वा उत श्वेतं वसोधितिर्निरेके वायुरग्रे गायज्ञप्रेसा गन्धन्मनसा यज्ञम् शिवो नियुद्ध शिवाभिः प्रयाभिर्यासेदाश्वाज्ञ समच्छानियुद्धर्वाय इष्टये दुरोणे निनारयज्ञ सुभोज संयुवस्वनि वीरङ्गव्यमश्वञ्चरधाः वायो येते सहस्रिणो रथासस्तेभिरागहे नियुत्वान् सोमापीतये एकया च दशभिश्च स्वभूते त्वाभ्यामिष्टये विघ्नशते च तिस्रभिश्च वहसे तृघ्नशता च नियुद्धर्वाय इहता विमुञ्च नियुत्वान्वाय आगह्य यज्ञ शुक्रो आयामिते गन्ताः संपदो गृहम् वायो शुक्रो आयामिते मध्वो अग्रम् दिविष्टिषु आयाहि सोमापीतये स्पार्हो देवनियुत्वाता आनो नियुद्धशतिनेभिरध्वरज्ञ सहस्रिणेभिरुपयाहि यज्ञम् वायो अस्मिन् सवनेमादयस्व यूयं पात स्वस्तिभिः सदा नः तव वायर्तस्पते त्वष्टर्जामातरद्भुता अवाज्ञस्यावृणीमहे हिरण्यगर्भ इत्येषः येनाद्योरुग्रा पृथिवी च दृह्ला येन स्वास्थ्यभितं येन नागाः यो अन्तरिक्षे रजसो विमानः कस्मै देवाय हविषा विधेमा यं क्रन्दासे अवसादस्तभाने अभ्यक्षेतां मनसा रजमाने यत्राधिसोर उदितो विभाति कस्मै देवाय हविषा विधेमाम् आपो हयद्बृहतेर्विश्वमायन् गर्भं दधाना जनयन्तेरग्निम् ततो देवानाग्नसमवर्तता सुरेकः कस्मै देवाय हविषा विधेमाम् यश्चिदापो महिना पर्यपश्यदक्ष दधाना जनयन्तेर्यज्ञम् यो देवेष्वधि देव एक आसेत् कस्मै देवाय हविषा विधेमाम् मानो हिज्ञसे जनिताय पृथिव्या यो वा दिवज्ञ सत्यधर्मा जजाना यश्चापश्चन्द्रा बृहतेर्जजान कस्मै देवाय हविषा विधेमा
प्रजापतेन त्वदेतान्यन्यो विश्वा रूप प्रजापतेन त्वदेतान्यन्यो विश्वा जातानि परिता बभूव यत्कामास्ते जुहुमस्तन्नो अस्तु वयज्ञस्यामपदयोरयीणाम् अग्नयोऽग्निपवस सुवोर्जमिषञ्चनः ओरे भस्मदुच्छनाम् अग्नेपवस्वस्वपा अस्मे वर्चस्ववीर्यम् दधाद्रयम् मयि पोषम् अग्निर्षिः पवमानः पाञ्चजन्यः पुरोहितः तमे महे महागयम् अभित्वा शूरणो नुमो दुग्धाय वधेनवाः ईशानमस्य जगात स्वर्दृशमीशानमिन्द्र तस्थुषाः न त्वावाहो अन्यो दिव्यो न पार्थिवो न जातो न जानिष्यते अश्वायन्तो मघवन्निन्द्रवाजिनो गव्यन्तस्त्वा हवामहे त्वामेध्य हवामहे सातो वाजस्य कारवाः त्वां वृत्रेष्विन्द्रसत्पादिन्नरस्त्वाङ्गाष्ट स्वर्वतः सत्त्वन्नश्चित्रवज्रहस्तभृणुयामहस्तवानो अद्रिवः रामश्वज्ञरध्यामिन्द्रसङ्केर सत्रावाजन्न जिग्युषे कया नश्चित्र आभोवधूते सदा वृधः सखा कया सचेष्टया वृता कस्त्वा सत्यामदाहनां मग्निष्ठ मत्सदन्धसः गृह्ला चेदारो जैवस अभेषणः सखे नामभिताचरद्रूणां शतं भावास्युतये यज्ञाव अग्नये गिरा गिरा च दक्षसे प्रप्रावयममृतं जातवेदसं प्रियं मित्रं नाशग्नशिषम् ओर्जानपातज्ञसहिनायमस्मयुर्दाशेम हव्यदादये भवद्वाजेष्वपिता भवद्वृध उत त्राता तनूनाम् संवत्सरसे परिवत्सरसे दावत्सरसे वत्सरसे वत्सरसे उषसस्ते कल्पन्दामहोरास्त्रास्ते कल्पन्दामर्धमास ते कल्पन्दामाशास्ते कल्पन्दामृतवस्ते कल्पन्दाज्ञ संवत्सरस्ते कल्पताम् प्रेत्यायते सुञ्चाञ्च प्रचसारया स्वपर्णचिदासितया देवतायाङ्गिरस्व ध्रुवस्येदा ॐ इन्द्र अग्नि लोकयोर्विधृत्यै अधृते भव एषा यन्मध्यमाचितिरन्तरिक्षमि भव एषेन्द्र अग्नि इत्याहेन्द्राग्नि वै देवानामोजो भृता वोजसैवैनामन्तरिक्षे चिनुते धृत्यै स्वजमातर्नामुपदधात्यन्तरिक्षं वै स्वजमातर्नान्तरिक्षमेवोपधत्ते श्वमुप
घ्रापयति प्राणमेवास्य अंदधात्यथो अप्राजापत्यो वा अश्वः प्रजापतिनैवाग्निञ्चिनुते स्वयमातुर्ना भवति प्राणानामुत्सृष्ट्या अथो सुवर्गस्य लोकस्यानुख्यात्यै देवानां वै सुवर्गं लोकं यतां दिशः समप्लीयन्त त एतादिश्या अपश्यन्ता उपादथ तथाभिर्वेते दिशो दृगंहन् यद्दिश्या उपदधाति दिशां विधृत्यै दशप्राणभृतः पुरस्तादुपा प्राणानाधृत्य प्राणानेव पुरस्ताद्धत्ते तस्मात् पुरस्तात् प्राणात् ज्योतिष्मतीमुत्तमामुपदधाति तस्मात् प्राणानां वाग्ज्योतिरुत्तमा दशोपदधाति दश अक्षरा विराट् विराट् छन्दसां ज्योतिर्ज्योतिरेव पुरस्ताद्धत्ते तस्मात् पुरस्तात् ज्योतिरुपास्महे छन्दागुंसि पशुष्वाजिमयुस्तान् बृहत्युदजयत्तस्मात् बार्हताः पशव उच्यन्ते मा छन्द इति दक्षिणत उपदधाति तस्माद्दक्षिणावृतो मासा आह पृथिवी छन्द इति पश्चात् प्रतिष्ठित्या अग्निर्देवतेत्युत्तरत ओजो वा अग्निरोज एवोत्तरतो धत्ते तस्मादुत्तरतोऽभिप्रयायी जयति षट्त्रिगुंशत् सम्पद्यन्ते षट्त्रिगुंशदक्षरा बृहती बार्हताः पशवो बृहत्यैवास्मै पशूनवरुन्धे बृहती छन्दसा गुस्वारा अज्यं परीयाय यस्यैता उपधीयन्ते गच्छति स्वारा अज्यं सप्तबालखिल्याः पुरस्तादुपदधाति सप्त पश्चात् सप्त वै शीर्षण्याः प्राणात् वाबवा अंशौ प्राणानागुंसवीर्यत्वाय मूर्धा शिराडिति पुरस्तादुपदधाति यन्त्रीराडिति पश्चात् प्राणानेवास्मै समीचो दधाति
देवा वै यज्ञे कुर्वत तदसुरा अकुर्वत ते देवा एता अक्षिणया स्तोमीया अपश्यन् ता अन्यथा नोच्यान्यथोपादधत तदसुरानान्ववायन्ततो देवा अभवन् परासुराय दक्षिणया स्तोमीया अन्यथा नोच्यान्यथोपदधाति भ्रातृव्याभिभूत्यै भवत्यात्मना परा अस्य भ्रातृव्यो भवति आशुस्त्रिवृदिति पुरस्तादुपदधाति यज्ञमुखं वै त्रिवृद्यज्ञमुखमेव पुरस्ताद्वियातयति व्योम सप्तदश इति दक्षिणतोऽन्नं वै व्योमान्नगं सप्तदशोऽन्नमेव दक्षिणतो धत्ते तस्माद्दक्षिणेनान्नमद्यते धरुण एकविगुंश इति पश्चात् प्रतिष्ठा वा एकविगुंशः प्रतिष्ठित्यै भान्तः पञ्चदश इत्युत्तरतः ओजो वै भान्त ओजः पञ्चदश ओज एवोत्तरतो धत्ते तस्मादुत्तरतोऽभिप्रयायी जयति प्रतूर्तिरष्टादश इति पुरस्तादुपदधाति द्वौ त्रिवृतावभिपूर्वं यज्ञमुखे वियातयत्यभिवर्तः स विगुंश इति दक्षिणतोऽन्नं वा अभिवर्तोऽन्नगं स विगुंशोऽन्नमेव दक्षिणतो धत्ते तस्माद्दक्षिणेनान्नमद्यते वर्चो ओद्वा विगुंश इति पश्चाद्यद्विगुंशतिः द्वे तेन विराजो यद्वे प्रतिष्ठातेन विराजो रेवाभिपूर्वमन्नाद्ये प्रतिष्ठति तपो नवदश इत्युत्तरतस्तस्मात् सव्यो हस्तयोः तपस्वितरो योनिश्चतुर्विगुंश इति पुरस्तादुपदधाति चतुर्विगुंशत्यक्षरा गायत्री गायत्री यज्ञमुखं यज्ञमुखमेव पुरस्ताद्वियातयति गर्भाः पञ्चविगुंश इति दक्षिणतोऽन्नं वै गर्भा अन्नं पञ्चविगुंशोऽन्नमेव दक्षिणतो धत्ते तस्माद्दक्षिणेनान्नमद्यते ओजस्त्रिनव इति पश्चादिमे वै लोकास्त्रिनव हेष्वेव लोकेषु प्रतितिष्ठति सम्भरणस्त्रयो विगुंश इत्युत्तरतस्तस्मात् सव्यो हस्तयोः सम्भार्यतरः कर्तुरेकत्रिगुंश इति पुरस्तादुपदधाति वाग्वै क्रतुर्यज्ञमुखं वाग्यज्ञमुखमेव पुरस्ताद्विजातयति ब्रध्नस्य विष्टपञ्चतुस्त्रिगुंश इति दक्षिणतो सौवा आदित्यो ब्रध्नस्य विष्टपं ब्रह्मवर्चसमेव दक्षिणतो धत्ते तस्माद्दक्षिणोर्धो ब्रह्मवर्चसितरः प्रतिष्ठात्रयस्त्रिगुंश इति पश्चात् प्रतिष्ठित्यै नाकषट्त्रिगुंश इत्युत्तरतः सुवर्गो वै लोको नाकः सुवर्गस्य लोकस्य समष्ट्यै अग्नेर्भागोऽसीति पुरस्तादुपदधाति यज्ञमुखं वा अग्निर्यज्ञमुखं दीक्षायज्ञमुखं ब्रह्मयज्ञमुखं त्रिवर्यज्ञमुखमेव पुरस्ताद्वियातयति नृचक्षसां भागोऽसीति दक्षिणतः शुश्रुवागुंसो वै नृचक्षसोऽन्नन्धाता जाता यैवास्मा अन्नमपि दधाति तस्माज्जातोऽन्नमत्ति जनित्रग्स्पृतगं सप्तदशस्तोम इत्याहान्नं वै जनित्रमन्नगं सप्तदशोऽन्नमेव दक्षिणतो धत्ते तस्माद्दक्षिणेनान्नमद्यते मित्रस्य भागोऽसीति पश्चात् प्राणो वै मित्रोपानो वरुणः प्राणापानावेवास्मिन् दधाति दिवो वृष्टिर्वाता अस्पृता एकविगुंशस्तोम इत्याह प्रतिष्ठा वा एकविगुंशः प्रतिष्ठित्या इन्द्रस्य भागोऽसीत्युत्तरत ओजो वा इन्द्र ओजो विष्णुरोजः क्षत्रमोजः पञ्चदश ओज एवोत्तरतो धत्ते तस्मादुत्तरतोऽभिप्रयायी जयति वसूना भागोऽसीति पुरस्तादुपदधाति यज्ञमुखं वै वसवो यज्ञमुखगं रुद्रा यज्ञमुखं चतुर्विगुंशः यज्ञमुखमेव पुरस्ताद्वियातयत्यादित्यानां भागोऽसीति दक्षिणतोऽन्नं वा आदित्या अन्नं मरुतोऽन्नं गर्भ अन्नं पञ्चविगुंशोऽन्नमेव दक्षिणतो धत्ते तस्माद्दक्षिणेनान्नमद्यते दित्यै भागोऽसीति पश्चात् प्रतिष्ठा वा अदितिः प्रतिष्ठा पूषा प्रतिष्ठा त्रिनवः प्रतिष्ठित्यै देवस्य सवितुर्भागोऽसीत्युत्तरतो ब्रह्म वै देवः सविता ब्रह्म बृहस्पतिर्ब्रह्म चतुष्टोमो ब्रह्मवर्चसमेवोत्तरतो धत्ते तस्मादुत्तरोर्धो ब्रह्मवर्चसितरः सावित्रवती भवति प्रसूत्यै तस्माद्ब्राह्मणानामुदीची सनिः प्रसूता धर्त्रश्चतुष्टोम इति पुरस्तादुपदधाति यज्ञमुखं वै धर्त्रो यज्ञमुखं चतुष्टोमो यज्ञमुखमेव पुरस्ताद्वियातयति यावाना भागोऽसीति दक्षिणतो मासा वै यावा अर्धमासा अयावाः
तस्माद्दक्षिणावृतो मासा अन्नं वै या वा अन्नं प्रजा अन्नमेव दक्षिणतो धत्ते तस्माद्दक्षिणेनान्नमद्यतरुभूणाम् भागोऽसीति पश्चात् प्रतिष्ठित्यै विभर्तो अष्टाचत्वारिगुंश इत्युत्तरतो नयोर्लोकयोः सवीर्यत्वाय तस्मादिमौ लोकौ समावद्वीर्यौ यस्य मुख्यवतीः पुरस्तादुपधीयन्ते मुख्य एव भवति आस्य मुख्यो जायते यस्यान्नपतिर्दक्षिणतोऽत्यन्नमास्य अन्नादो जायते यस्य प्रतिष्ठापतिः पश्चात् प्रत्येव तिष्ठति यस्योजस्वतीरुत्तरत ओजस्व्येव भवति आस्योजस्वी जायतेऽर्को वा एष यदग्निस्तस्यैतदेव स्तोत्रमेतच्छस्त्रम् यदेषा विधा विधीयतेऽर्क एव तदर्क्यमनुविधीयतेत्यन्नमास्य अन्नादो जायते यस्यैषा विधा विधीयते य उचैनामेवं वेद सृष्टिरुपदधाति यथा सृष्टमेवावरुन्धे न वा इदं दिवाननक्तमासीदव्यावृत्तन्ते देवा एताभ्युष्टिरपश्यन्ता उपादधत ततो वा इदं व्यौ उच्छद्यस्यैता उपधीयन्तेऽप्येवास्मा उच्छत्यथोतम एवापहते अग्ने जातान् प्रणुदानः सपत्नानिति पुरस्तादुपदधाति जातानेव भ्रातृव्यान् प्रणुदते सहसा जातानिति पश्चाज्जनिष्यमाणानेव प्रतिनुदते चतुश्चत्वारिगुंशस्तोम इति दक्षिणतो ब्रह्मवर्चसं वै चतुश्चत्वारिगुंशो ब्रह्मवर्चसमेव दक्षिणतो धत्ते तस्माद्दक्षिणोऽर्धो अब्रह्मवर्चसितरः षोडशस्तोम इत्युत्तरत ओजो वै षोडश ओज एवोत्तरतो धत्ते तस्मादुत्तरतोऽभिप्रयायी जयति वज्रो वै चतुश्चत्वारिगुंशो वज्रः षोडशो यदेते इष्टके उपदधाति जातागश्चैव जनिष्यमाणागश्च भ्रातृव्यान् प्रणुद्य वज्रमनुप्रहरति स्तृत्यै पुरीशवतीं मध्य उपदधाति पुरीशं वै मध्यमात्मनः सात्मानमेवाग्निञ्चिनुते सात्मामुष्मिन्लोके भवति य एवं वेदैतावाः य एवं वेदैतावा असपत्नानामेष्टकायस्यैता उपधीयन्ते नास्य सपत्नो भवति पशुर्वा एष यदग्निर्विराज उत्तमायाञ्चित्यामुपदधाति विराजमेवोत्तमा पशुषु दधाति तस्मात्पशुमानुत्तमा वाचं वदति दश दशोपदधाति सवीर्यत्वाया अक्षणयोपदधाति तस्मादक्षणया पशवोऽङ्गानि प्रहरन्ति प्रतिष्ठित्यै यानि वै छन्दागुंसि सुवर्ग्या अन्यासन्तैर्देवाः सुवर्गं लोकमायन्ते न ऋषयः अश्राम्यन्ते तपोतप्यन्त तानि तपसा पश्यन्तेभ्य एता इष्टकानि रमिमते वश्छन्दो परिवश्छन्द इति ता उपादधत ताभिर्वै ते सुवर्गं लोकमायन यदेता इष्टका उपदधाति यान्येव छन्दागुंसि सुवर्ग्याणि तैरेव यजमानः सुवर्गं लोकमेति यज्ञेन वै प्रजापतिः प्रजा असृजता तास्तोमभागैरेवासृजत यत्स्तोमभागा उपदधाति प्रजा एव तद्यजमानः सृजते बृहस्पतिर्वा एतद्यज्ञस्य तेजः समभरद्यत्स्तोमभागा यत्स्तोमभागा उपदधाति स तेजसमेवाग्निञ्चिनुते बृहस्पतिर्वा एतां यज्ञस्य प्रतिष्ठामपश्यत् यत्स्तोमभागा उपदधाति यज्ञस्य प्रतिष्ठित्यै सप्त सप्तोपदधाति सवीर्यत्वाय तिस्रो मध्ये प्रतिष्ठित्यै रश्मिरित्येवादित्यमसृजत प्रेतिरिति धर्ममन्वितिरिति दिवगं सन्धिरित्यन्तरिक्षं प्रतिधिरिति पृथिवीं विष्टम्भ इति वृष्टिं प्रवेत्य हरनुवेति रात्रिमुषिगिति वसून्प्रकेत इति रुद्रान् सुदीतिरित्यादित्यानोज इति पितृगस्तन्तुरिति प्रजाः पृतनाषाडिति पशून् रेवदित्योषधीः अभिजिदसि युक्तग्रावेन्द्रायत्वेन्द्रं जिन्वेत्येव दक्षिणतो वज्रम् पर्यौहदभिजित्यैताः प्रजा अपप्राणा असृजत ताः स्वधिपतिरसीत्येव प्राणमदधात् यन्तेत्यपानगं सगं सत्प इति चक्षुर्वयोधा इति श्रोत्रम् ताः प्रजाः प्राणतीरपानतीः पश्यन्ति शृण्वतीर्न मिथुनी अभवन् तासु त्रिवृदसीत्येव मिथुनमदधात् ताः प्रजा मिथुनी भवन्तीः न प्राजायन्त ताः सगो रोहोऽसि नीरोहोऽसीत्येव प्राजनयत्ताः प्रजाः प्रजाता न प्रत्यतिष्ठन् तावसि गोसि वेषश्लिरसि वत्यष्टिरसीत्येवैषु लोकेषु प्रत्यस्थापयत्
यदाह वसुकोऽसि वेषष्टिरसि वस्यष्टिरसीति प्रजा एव प्रजाता एषु लोकेषु प्रतिष्ठापयति सात्मान्तरिक्षगं रोहति सप्राणो प्राणापानाभ्यां भवति य एवं वेद नाकसद्भिर्वै देवाः सुवर्गं लोकमायन्तन्नाकसदा अन्नाकसत्त्वं यन्नाकसद उपदधाति नाकसद्भिरेव तद्यजमानः सुवर्गं लोकमेतु सुवर्गो वै लोको नाको यस्यैता उपधीयन्ते नास्माकं भवति यजमानायतनं वै नाकसदो यन्नाकसद उपदधात्यायतनमेव तद्यजमानः कुरुते पृष्ठानां वा एतत्तेजः संभृतं यन्नाकसदो यन्नाकसद उपदधाति पृष्ठानामेव तेजो वरुन्धे पञ्चचोडा उपदधाति अप्सरस एवैनमेता भूता अमुष्मिन् लोक उपसेदेथोतनोपानीरेवैताः यजमानस्य यन्विष्यात्तमुपदध्यायेदेताभ्य एवैनं देवताभ्य आवृष्यति ताजगार्तिमार्च्छत्युत्तरानाकसद्भ्य उपदधाति यथा जायामानीया गृहेषु निषादयति तादृगेव तत्पश्चात् प्राचीमुत्तमामुपदधाति तस्मात्पश्चात् प्राचीपत्न्यन्वा अस्ते स्वजमातुर्नाञ्च विकर्णीञ्च उत्तमे उपदधाति प्राणो वै स्वजमातुर्नायुर्विकर्णी प्राणञ्चैवायुश्च प्राणानामुत्तमौ धत्ते तस्मात् प्राणश्चायुश्च प्राणानामुत्तमौ नान्यामुत्तरामिष्टकामुपदध्याद्यदन्यामुत्तरामिष्टकामुपदध्यात् पशूनाञ्च यजमानस्य च प्राणञ्चायुश्चापि दध्यात् तस्मान्नान्योत्तरेष्टकोपधेया अस्वजमातुर्नामुपदधाति असौ वै स्वजमातुर्नामोमेवोपधत्तेष्वमुपघ्रापयति प्राणमेवास्या अन्दधाति अथो अप्राजापत्यो वा अश्वः प्रजापतिनैवाग्निञ्चिनुते स्वजमातुर्ना भवति प्राणानामुत्सृष्ट्या अथो सुवर्गस्य लोकस्यानुख्यात्या एषा वै देवानां विक्रान्तिर्यद्विकर्णी यद्विकर्णीमुपदधाति देवानामेव विक्रान्तिमनुविक्रमत उत्तरत उपदधाति तस्मादुत्तरत उपचारोऽग्निर्वायुमती भवति समिध्यै छन्दागस्युपदधाति पशवो वै छन्दागंसि पशूनेवावरुन्धे छन्दागंसि वै देवानां वामं पशवो वाममेव पशूनवरुन्धे एतागं ह वै यज्ञसेनश्चैत्रियायणश्चितिं विदाञ्चकारतया वै स पशूनवारुन्धयदेतामुपदधाति पशूनेवावरुन्धे गायत्रीः पुरस्तादुपदधाति तेजो वै गायत्री तेज एव मुखतो धत्ते मूर्धन्वतीर्भवन्ति मूर्धानमेवैनगं समानाना अङ्करोति त्रिष्टुभ उपदधातीन्द्रियं वै त्रिष्टुगिन्द्रियमेव मध्यतो धत्ते जगतीरुपदधाति जागता वै पशवः पशूनेवावरुन्धे नुष्टुभ उपदधाति प्राणा वा अनुष्टुप् प्राणानामुत्सृष्ट्ये बृहतीरुष्णिहा आह पङ्क्तिरक्षरपङ्क्तिरिति विषुरूपाणि छन्दागस्युपदधाति विषुरूपा वै पशवः पशवः श्रेयो वसीय आयत्सम्भूतं भूतं चित्रः केतुः प्रभानाभान् सम्भान् ज्योतिष्मागस्तेजस्वानातपग्गस्तपन्नभितपन् रोचनो रोचमानः शोभनः शोभमानः कल्याणः
చూచి వచ్చితి నీవున్న చోటికి తోడెదెచ్చితి చేత పెండ్లాడు చిత్తగించవయ్యా చూచి వచ్చితి నీవున్న చోటికి తోడెదెచ్చితి చేత పెండ్లాడు చిత్తగించవయ్యా హరి లలితాంగి జవరాలు లావణ్యవతీకే కలువ కంటి మంచి కంబు కంటి లలితాంగి జవరాలు లావణ్యవతీకే కలువ కంటి మంచి కంబు కంటి జలజవదనా జలజవదన చక్రజ ఘన సింహ మధ్య కలిరుబోడి సక్కదనమీట్టిదయ్య జలజవదన చక్రజ ఘన సింహ మధ్య కలిరుబోడి సక్కదనమీట్టిదయ్య హరి చూచి వచ్చితి నీవున్న చోటికి తోడెదెచ్చితి చేత పెండ్లాడు చిత్తగించవయ్యా అలివేణి మిగుల నీలాలక శశిబాల మలయ జగంధి మహామానినీకే అలివేణి మిగుల నీలాలక శశిబాల మలయ జగంధి మహామానినీకే పెలుచు మరుని విండ్ల బొమ్మలది చారు బింబోష్టి కలిత కుందರದ చక్కదనమీట్టిదయ్య పెలుచు మరుని విండ్ల బొమ్మలది చారు బింబోష్టి కలిత కుందರದ చక్కదనమీట్టిదయ్య హరి చూచి వచ్చితి నీవున్న చోటికి తోడెదెచ్చితి చేత పెండ్లాడు చిత్తగించవయ్యా
छन्दागुंसि विशुरूपानेव पशूनवरुन्धे विशुरूपमस्य गृहे दृश्यते यस्यैता उपधीयन्ते य उचैना एवं वेदातिच्छन्दसमुपदधात्यतिच्छन्दा वै सर्वाणि छन्दागुंसि सर्वेभिरेवैनं छन्दोभिश्चिनुते वर्ष्म वा एषा छन्दसा यदतिच्छन्दा यदतिच्छन्दसमुपदधाति वर्ष्मैवैनगं समानाना अङ्करोति द्विपदा उपदधाति द्विपाद्यजमानः प्रतिष्ठित्यै सर्वाभ्यो वै देवताभ्योऽग्निश्चीयते यत्सयुजो नोपदध्यात् देवता अस्याग्निं वृञ्जीरन् यत्सयुज उपदधा अत्यात्मनैवैनगं सयुजं चिनुते नाग्निनाव्यर्ध्यतेऽथो यथा पुरुषस्नावभिः सन्तत एवमेवैताभिरग्निः सन्ततोऽग्निना वै देवास्तु वर्गं लोकमायन्ता अमोः कृत्तिका अभवन् यस्यैता उपधीयन्ते सुवर्गमेव लोकमेति गच्छति प्रकाशं चित्रमेव भवति मण्डलेष्टका उपदधाति मे वै लोका मण्डलेष्टका इमे खलु वै लोका देवपुरा एव प्रविशति नार्तिमार्च्छत्यग्निञ्जिज्ञानो विश्वज्योतिष उपदधाति माने वै ताभिर्लोकान् ज्योतिष्पतः कुरुतेऽथो प्राणानेवैता यजमानस्य दाध्रति एता वै देवता अस्सुवर्ग्या अस्ता एवान्वारभ्य सुवर्गं लोकमेति वृष्टिसनीरुपदधाति वृष्टिमेवावरुन्धे यदेकदोपदध्यादेकमृतुं वर्षेदनुपरिहारगुं साधयति तस्मात् सर्वान् ऋतून् वर्षति पुरोवातसनिरसीत्याहैतद्वै वृष्ट्यैरूपगं रूपेणैव वृष्टिमवरुन्धे संयानीभिर्वै देवा इमान् लोकान् समयुस्तत्संयानी नागो संयानि त्वं यत्संयानीः उपदधाति यथाप्सुना वा संयात्येवमेवैताभिः यजमान इमान् लोकान् संयाति प्लवो वा एषोऽग्नेः यत्संयानीर्यत्संयानीरुपदधाति प्लवमेवैतमग्नज उपदधात्युतयस्यैतासूपहितासु आपोऽग्निगोहरञ्च हृत एवास्याग्निरादित्येष्टका उपदधाति आदित्या वा एतं भूत्यै प्रतिनुदन्ते यो लम्भूत्यै सन्भूतिन्न प्राप्नोत्यादित्या एवैनं भूतिं गमयञ्च सौ वा एतस्यादित्यो रुचमादत्ते यो अग्निं चित्वा न रोचते यदादित्येष्टका उपदधात्यसा वेवास्मिन्नादित्यो रुचं दधाति यथासो देवानागं रोचते एवमेवैष मनुष्यानागो रोचते घृतेष्टका उपदधाति एतद्वा अग्नेः प्रियं धाम यद्घृतं प्रियेणैवैनं धाम्ना समर्थयति अथो तेजसानुपरिहारगुं साधयत्यपरिवर्गमेवास्मिन् तेजो दधाति प्रजापतिरग्निमचिनुत स यशसा व्यार्ध्यतस एता यशोदा अपश्यत्ता उपाधत्तताभिर्वै स यश आत्मन्न धत्त यद्यशोदा उपदधाति यश एव ताभिर्यजमान आत्मन् धत्ते पञ्चोपदधाति पाङ्क्तः पुरुषो यावानेव पुरुषस्तस्मिन् यशो दधाति देवासुराः संयत्ता आसन् अग्नये स्वाहा कृत्तिकाभ्यः स्वाहा अम्बायै स्वाहा दुलायै स्वाहा नितत्यै स्वाहा अभ्रयन्त्यै स्वाहा मेघयन्त्यै स्वाहा वर्षयन्त्यै स्वाहा चुपुनीकायै स्वाहा ॐ पूर्णाहुतिमुत्तमाञ्जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अथो इयं वै पूर्णाहुतिः अस्यामेव प्रतिष्ठति ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् स्वाहा ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् स्वाहा చూచి నీ పెండికి సోవాన పాడి ముగా
చూచి చూచి నీ పెండికి సోవాన పాడేముగాక నీ చేతలిట్టివై నేర్చగలమా
ननाथो ननाथः सदा वेङ्कटेशं स्मरामि स्मरामि हरे वेङ्कटेश प्रसीद प्रसीद प्रियं वेङ्कटेश प्रयच्छ प्रयच्छ